नारायणीयं दशकं 4 श्लोका 9 त्वत् समाधि विजये त्वत् समाधि विजये त्वत् समाधि विजये तु यः पुनः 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 त्वत् समाधि विजये तु यः पुनः त्वत् समाधि विजये तु यः पुनः त्वत् समाधि विजये तु यः पुनः मंक्षु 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 मोक्षरसिकः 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 मंक्षु मोक्षरसिकः मंक्षु मोक्षरसिकः मंक्षु मोक्षरसिकः क्रमेण वा क्रमेण वा क्रमेण वा मंक्षु मोक्षरसिकः क्रमेण वा मंक्षु मोक्षरसिकः क्रमेण वा मंक्षु मोक्षरसिकः क्रमेण वा त्वत् समाधि विजये तु यः पुनः त्वत् समाधि विजये तु यः पुनः त्वत् समाधि विजये तु यः पुनः मंक्षु मोक्षरसिकः क्रमेण वा मंक्षु मोक्षरसिकः क्रमेण वा मंक्षु मोक्षरसिकः क्रमेण वा त्वत् समाधि विजये तु यः पुनः मंक्षु मोक्षरसिकः क्रमेण वा त्वत् समाधि विजये तु यः पुनः मंक्षु मोक्षरसिकः क्रमेण वा त्वत् समाधि विजये तु यः पुनः मंक्षु मोक्षरसिकः क्रमेण वा योगवश्यं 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 अनिलम् अनिलम् अनिलं योगवश्यमनिलं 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 षड् आश्रयैः षड् आश्रयैः षड् आश्रयैः षडाश्रयैः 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 योगवंशमनिलं षडाश्रयैः योगवंशमनिलं षडाश्रयैः योगवंशमनिलं षडाश्रयैः उन्नयति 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 अज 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 उन्नयत्यज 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 सुषुम्नया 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 शनैः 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 सुषुम्नया शनैः सुषुम्नया शनैः सुषुम्नया शनैः उन्नयत्यज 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 सुषुम्नया शनैः सुषुम्नया शनैः सुषुम्नया शनैः उन्नयत्यज सुषुम्नया शनैः उन्नयत्यज सुषुम्नया शनैः उन्नयत्यज सुषुम्नया शनैः योगवंशमनिलं षडाश्रयैः योगवंशमनिलं षडाश्रयैः योगवंशमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः उन्नयत्यज सुषुम्नया शनैः उन्नयत्यज सुषुम्नया शनैः योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः त्वत् समाधि विजये तु यः पुनः मंक्षु मोक्षरसिकः क्रमेण वा त्वत् समाधि विजये तु यः पुनः मंक्षु मोक्षरसिकः क्रमेण वा त्वत् समाधि विजये तु यः पुनः मंक्षु मोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः योगवश्यमनिलं षडाश्रयैः
उन्नयत्यज सुषुम्नया शनैः त्वत्समाधिविजये तु यः पुनः मंक्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः त्वत्समाधिविजये तु यः पुनः मंक्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः त्वत्समाधिविजये तु यः पुनः मंक्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः त्वत्समाधिविजये तु यः पुनः मंक्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः त्वत्समाधिविजये तु यः पुनः मंक्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः त्वत्समाधिविजये तु यः पुनः मंक्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः त्वत्समाधिविजये तु यः पुनः मंक्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः त्वत्समाधिविजये तु यः पुनः मंक्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः त्वत्समाधिविजये तु यः पुनः मंक्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः।